लिनक्स मध्ये नियतसञ्चिकाभिः सह कार्यम् इति एतस्मिन् स्पोकेन ट्यूटोरियल् मध्ये स्वागतम्। सन्धारिकाः सञ्चिकाः च एकीभूय लिनक्स फिले सिस्टम् रचयन्ति। सन्धारिकाभिः सह कथं कार्यम् इति अस्माभिः आदावेव पूर्वस्मिन् पाठे दृष्टमस्ति। भवान् एनं पाठम् अस्मिन् जालपुटे पश्येत्। नियतसञ्चिकाः कथं नियन्त्रणीयाः इति अस्मिन् पाठे वयं द्रक्ष्यामः। कैट् आदेशम् उपयुज्य सञ्चिका कथं निर्मातव्या इति अस्माभिः आदावेव अन्यस्मिन् पाठे दृष्टमस्ति। अधिकविवरणार्थम् अस्य जालपुटस्य सम्पर्कं करोतु। अथ पश्यामः एकस्थानीयसञ्चिकायाः अन्यस्थाने प्रतिकृतिः कथं करणीया इति। एतन्निमित्तम् अस्माकं समीपे सीपी आदेशः अस्ति। पश्यामः तर्हि आदेशः कथं प्रयुज्यते इति। सञ्चिकायाः प्रतिकृतिं कर्तुं टङ्कयामः सीपी स्पेस् एकः अधिकः वा पर्यायः स्पेस् सोर्स सञ्चिकायाः नाम स्पेस् गन्तव्य सञ्चिकायाः नाम। युगपदेव नैकानां सञ्चिकानां प्रतिकृतिं कर्तुं वयं लिखामः सीपी स्पेस् एकः अधिकः वा पर्यायः सोर्स सञ्चिकायाः नाम। यासां सञ्चिकानां प्रतिकृतिः करणीया तासां तथैव यस्यां सन्धारिकायां ताः सञ्चिकाः समाविष्टाः भवेयुः तस्याः इत्युक्ते गन्तव्यस्थानस्य नाम। अधुना उदाहरणं पश्यामः। प्रथमं तावत् टर्मिनल उद्घाटयामः। अस्मत् सविधे गृहसन्धारिकायां टेस्ट1 नाम्ना सञ्चिका आदावेव अस्ति। टेस्ट1 मध्ये किमस्ति इति द्रष्टुं वयं टङ्कयामः कैट् स्पेस् टेस्ट1 Enter नुदतु। वयं पश्यामः यत् टेस्ट1 इत्यस्याः सामग्री दृश्यते इति। अधुना यदि वयं तस्याः प्रतिकृतिं टेस्ट2 नाम्नः अन्यसञ्चिकायां कर्तुम् इच्छामः तर्हि वयं लिखामः सीपी स्पेस् टेस्ट1 स्पेस् टेस्ट2 Enter नुदामः च। अधुना सञ्चिकायाः प्रतिकृतिः निर्मिता। यदि टेस्ट2 विद्यमाना नास्ति तर्हि प्रथमं सा निर्मातव्या। ततश्च टेस्ट1 इत्यस्याः सामग्रेः तस्यां प्रतिकृतिः कर्तव्या। यदि आदावेव निर्मिता अस्ति तर्हि सा निःसंशयं प्रतिसमाधत्ते। प्रतिकृतां सञ्चिकां द्रष्टुं टङ्कयामः कैट् स्पेस् टेस्ट2 Enter। भवान् भिन्नसन्धारिकातः भिन्नसन्धारिकायाम् अपि सञ्चिकानां प्रतिकृतिं कर्तुं शक्नोति। यथा टङ्कयतु सीपी स्पेस् /home/anirban/arc/demo1 इति सञ्चिकायाः नाम यस्याः प्रतिकृतिः करणीया अस्ति। /home/anirban/demo2 Enter नुदतु। अनेन किं भवेत् इति चेत् /home/anirban/arc/ इत्यस्याः मूलसन्धारिकायाः /home/anirban इत्यस्यां गन्तव्यसन्धारिकायां demo1 इत्यस्याः सञ्चिकायाः प्रतिकृतिः निर्मिता भवेत्। तस्याः प्रतिकृतिः च demo2 नाम्नः सञ्चिकायां निर्मिता भवेत्। तत्र demo2 अस्ति इति द्रष्टुं टङ्कयतु ls स्पेस् /home/anirban Enter नुदतु। येन भवान् अत्र demo2 द्रष्टुं शक्नोति। अग्रे गमनात् पूर्वं पटलं स्वच्छं कुर्मः। यदि गन्तव्यसन्धारिकायां सञ्चिकायाः नाम समानं भवतु इति भवान् इच्छति तर्हि भवता सञ्चिकानाम अपि न निर्देष्टव्यं भवेत्। यथा टङ्कयतु सीपी स्पेस् /home/anirban/arc/demo1 स्पेस् /home/anirban/ Enter नुदतु।
अनेन /home/anirban/arc/ इत्यस्यां सन्धारिकायां विद्यमानायाः डेमो1 सञ्चिकायाः प्रतिकृतिः /home/anirban इत्यस्यां सन्धारिकायां डेमो1 नाम्ना एव रक्षिता भवेत्। डेमो1 द्रष्टुं टङ्कयतु ls /home/anirban enter। येन भवान् तत्र डेमो1 सञ्चिकां द्रष्टुं शक्नोति। पुनः अग्रे गमनात् पूर्वं पटलं स्वच्छं कुर्मः। अन्यत् उदाहरणं यदा नैकानां सञ्चिकानां प्रतिकृतयः करणीयाः भवन्ति तदा सञ्चिकायाः गन्तव्यस्थानस्य नाम्नः आवश्यकता न भवति। वयं चिन्तयामः यत् अस्माकं गृहसन्धारिकायां सञ्चिकात्रयम् अस्ति टेस्ट1 टेस्ट2 टेस्ट3 च। अधुना वयं टङ्कयामः सीपी टेस्ट1 टेस्ट2 टेस्ट3 /home/anirban/testdir enter नुदतु। अनेन टेस्ट1 टेस्ट2 टेस्ट3 च इति अस्य सञ्चिकात्रयस्य प्रतिकृतिः तस्य नाम अपरिवर्त्य /home/anirban/testdir इत्यस्यां सन्धारिकायां रक्षिता भवेत्। अस्य सञ्चिकात्रयस्य प्रतिकृतिः सत्यमेव सञ्जाता इति द्रष्टुं वयं टङ्कयामः ls /home/anirban/testdir enter नुदामः। भवान् पश्यति यत् अस्यां सन्धारिकायां टेस्ट1 टेस्ट2 टेस्ट3 च सन्ति। सीपी इत्यनेन सह कार्यं कुर्वाणाः बहवः पर्यायाः सन्ति। अत्र वयं तेषु अधिकमहत्त्वपूर्णान् पर्यायान् एव द्रक्ष्यामः। प्रथमं तावत् अवसर्पिणीः प्रति पुनः गच्छामः। पर्यायेषु कैपिटल R इति महत्त्वपूर्णः पर्यायः यः सम्पूर्णसन्धारिका संरचनायाः पुनः प्रतिकृति निर्माणार्थं कारणीभूतः भवति। उदाहरणं पश्यामः। अथ टेस्टदिर् सन्धारिकायाः सामग्रेः टेस्ट नाम्नः सन्धारिकायां प्रतिकृतिं कर्तुं प्रयत्नं कुर्मः। तन्निमित्तं वयं टङ्कयामः सीपी /testdir/test enter नुदामः च। आउटपुट मेसेज इत्यनेन ज्ञायेत यत् सामान्यतः वयं सीपी आदेशेन सामग्रीं समाविशन्त्याः सन्धारिकायाः साक्षात् प्रतिकृतिं कर्तुं न शक्नुमः। किन्तु -R पर्यायेण तत् कर्तुं शक्यते। अधुना वयं टङ्कयामः सीपी -R testdir/test enter नुदामः। इदानीं सञ्चिकानां प्रतिकृतिः सञ्जाता। टेस्ट सन्धारिका सत्यमेव विद्यमाना अस्ति इति द्रष्टुं टङ्कयतु ls enter नुदतु च। भवान् पश्यति यत् टेस्ट सन्धारिका विद्यते। पटलं स्वच्छं कुर्मः। टेस्ट मध्ये विद्यमानां सामग्रीं द्रष्टुं टङ्कयतु ls test enter नुदतु। टेस्ट सन्धारिकायाः सामग्रीं भवान् द्रष्टुं शक्नोति। अधुना अवसर्पिणीः प्रति पुनः गच्छामः। अस्माभिः दृष्टमस्ति यत् आदावेव विद्यमानायां सञ्चिकायाम् अन्यसञ्चिकायाः प्रतिकृतिः क्रियते चेत् विद्यमाना सञ्चिका प्रतिसमाधत्ते। एका महत्त्वपूर्णा सञ्चिका अज्ञाततः प्रतिसमाधाता चेत् किं करणीयम्? ईदृशं मा भवेत् इति एतदर्थम् अस्मत्सविधे -b इति पर्यायः अस्ति। अनेन विद्यमानायाः प्रत्येकं गन्तव्यसञ्चिकायाः प्रतिलेखः निर्मीयते। वयं -i इति पर्यायम् अपि प्रयोक्तुं शक्नुमः। कस्याः अपि गन्तव्यसञ्चिकायाः प्रतिसमाधानात् पूर्वम् असौ सर्वदा सूचयति। अधुना पश्यामः यत् mv आदेशः कथं कार्यं करोति इति। असौ सञ्चिका नयनार्थं प्रयुज्यते। अधुना कथम् एषः उपयुक्तः
अस्य उपयोगद्वयं मुख्यमस्ति। सञ्चिकायाः सन्धारिकायाः वा नाम नवीकर्तुं तथैव भिन्नसन्धारिकायां सञ्चिकावर्गं नेतुम् असौ प्रयुज्यते। एमवी इति पर्यायः सीपी इत्यनेन समानः यः दृष्टपूर्वः। अतः शीघ्रं पश्यामः एमवी कथं प्रयुज्यते इति। वयं टर्मिनल उद्घाटयामः, टङ्कयामः च एमवी टेस्ट1 टेस्ट2 Enter नुदामः। अनेन गृहसन्धारिकायाम् आदावेव विद्यमानायाः टेस्ट1 इत्यस्याः सञ्चिकायाः टेस्ट2 इति एवं नाम परिवर्तनं भवेत्। यदि टेस्ट2 आदावेव विद्यमाना अस्ति तर्हि सा निस्संशयं प्रतिसमादध्यात्। यदि वयं सञ्चिकायाः प्रतिसमाधानात् पूर्वं सूचनाम् इच्छामः तर्हि वयं एमवी इति आदेशेन सह -i पर्यायं प्रयोक्तुं शक्नुमः। चिन्तयतु, अस्मत् सविधे अनिर्बन् नाम्नः अन्या सञ्चिका अस्ति। तां सञ्चिकाम् अपि वयं टेस्ट2 नाम्ना नवीकर्तुम् इच्छामः। टङ्कयामः एमवी -i अनिर्बन् टेस्ट2 Enter नुदतु। भवान् पश्यति यत् टेस्ट2 सञ्चिका प्रतिसमाधातव्या उत न इति पृच्छते। यदि वयं y नुदामः तदनु Enter नुदामः तर्हि सञ्चिका प्रतिसमाधाता भवेत्। सीपी इव वयं नैकाभिः सञ्चिकाभिः सह एमवी प्रयोक्तुं शक्नुमः, किन्तु अस्मिन् सन्दर्भे गन्तव्यस्थानं सन्धारिका स्यात्। अग्रे गमनात् पूर्वं पटलं स्वच्छं कुर्मः। चिन्तयतु, गृहसन्धारिकायां abc.txt, pop.txt, push.txt च इति सञ्चिका त्रयमस्ति। तत् अस्ति उत न इति द्रष्टुं टङ्कयतु ls Enter नुदतु। पश्यतु, सञ्चिकाः सन्ति एव pop.txt, push.txt, abc.txt। पटलं स्वच्छं कुर्मः। अधुना इदं सञ्चिकात्रयं टेस्टदिर् नाम्नः सन्धारिकायां नेतव्यम् अस्ति। तन्निमित्तं किं करणीयम् इति चेत् टङ्कयतु एमवी abc.txt pop.txt push.txt। ततः गन्तव्यस्थानस्य नाम यत् टेस्टदिर् इति अस्ति। Enter नुदतु। तत्त्रयं द्रष्टुं टङ्कयतु ls टेस्टदिर् Enter। भवान् सञ्चिकाः द्रष्टुं शक्नोति abc, pop, push.txt च। अधुना एमवी इत्यनेन सह कार्यं कुर्वाणान् पर्यायान् पश्यामः। अवसर्पिणीः प्रति गच्छेम। एमवी इति आदेशेन सह -b -backup वा पर्यायः अस्ति। अस्य कारणात् प्रतिसमाधानात् पूर्वं प्रत्येकं सञ्चिका गन्तव्यस्थाने प्रतिलिखिता भवेत्। अस्माभिः दृष्टपूर्वः -i पर्यायः कस्याश्चित् अपि गन्तव्यसञ्चिकायाः प्रतिसमाधानात् पूर्वं सूचनां करोति। rm इति द्रष्टव्यः अग्रिमः आदेशः अस्ति। असौ सञ्चिकाः उच्छेत्तुं प्रयुज्यते। टर्मिनल प्रति गच्छतु। टङ्कयतु च ls टेस्टदिर् Enter। वयं पश्यामः यत् faq.txt इति सञ्चिका नाम विद्यते एव। चिन्तयतु, वयं ताम् उच्छेत्तुम् इच्छामः। तन्निमित्तं वयं टङ्कयामः rm testdir/faq.txt। Enter। अनेन टेस्टदिर् सन्धारिकातः faq.txt सञ्चिका निष्कासिता भवेत्। सञ्चिका निष्कासिता अस्ति उत न इति द्रष्टुं पुनः टङ्कयतु ls टेस्टदिर् Enter नुदतु। वयं पश्यामः यत् faq.txt
टीएक्सटी इति सञ्चिका नैव दृश्यते। वयं नैकाभिः सञ्चिकाभिः सह अपि आरएम आदेशं प्रयोक्तुं शक्नुमः। टेस्टदिर् सन्धारिकायां सञ्चिकाद्वयमस्ति, एबीसी2 एबीसी1 च। चिन्तयतु वयं एबीसी2 एबीसी1 च इति सञ्चिकाद्वयं निष्कासयितुम् इच्छामः। तन्निमित्तं वयं टङ्कयामः आरएम टेस्टदिर् /एबीसी1 टेस्टदिर् /एबीसी2 Enter नुदामः च। अनेन एबीसी2 एबीसी1 च इति सञ्चिकाद्वयं टेस्टदिर् सन्धारिकात निष्कासितं भवति। तद्वयमपि निष्कासितम् अस्ति इति द्रष्टुं पुनः टङ्कयतु एलएस टेस्टदिर्। भवान् पश्यति यत् तत्र एबीसी2 एबीसी1 च नैव दृश्येताम्। अग्रे गमनात् पूर्वं पटलं स्वच्छीकुर्मः। अधुना अवसर्पिणीः प्रति गच्छेम। इदानीं यत् उक्तं तत् संक्षेपेण पश्यामः। एकां सञ्चिकाम् उच्छेत्तुं वयं आरएम सञ्चिकानाम च लिखामः। नैकाः सञ्चिकाः उच्छेत्तुं वयं आरएम तासां नामानि च लिखामः। अधुना आरएम आदेशस्य कतिचन पर्यायान् पश्यामः। कदाचित् सञ्चिका राइट इत्यनेन संरक्षिता भवति। तेन आरएम कारणात् सञ्चिका उच्छिन्ना न भवेत्। तदा अस्मत् सविधे -f इति पर्यायः अस्ति, येन सञ्चिका बलेन उच्छिन्ना भवेत्। अन्यः सामान्यः पर्यायः अस्ति -r पर्यायः। पश्यामः एषः पर्यायः कुत्र उपयोगी अस्ति इति। टर्मिनल प्रति गच्छामः। सन्धारिकाः उच्छेत्तुम् आरएम आदेशः सामान्यतः न प्रयुज्यते। तदर्थं rmdir इति आदेशः अस्ति। किन्तु सामान्यतः rmdir आदेशः सन्धारिकां तदैव उच्छिनत्ति यदा सा रिक्ता भवति। यदि वयं बहवः सञ्चिकाः उपसन्धारिकाः च समाविशन्तीं सन्धारिकाम् उच्छेत्तुम् इच्छामः तर्हि किं करणीयम् इति चेत् एतत् कर्तुं rm आदेशेन प्रयतामहे। टङ्कयामः rm ततः उच्छेत्तव्या सन्धारिका टेस्टदिर् इति। Enter नुदामः च। आउटपुट मेसेज तः ज्ञायते यत् rm आदेशेन वयं टेस्टदिर् उच्छेत्तुं न शक्नुमः। किन्तु यदि -r -f च एकत्रीकुर्मः तर्हि वयं तत् कर्तुं शक्नुमः। टङ्कयतु rm -rf टेस्टदिर् ततः च Enter नुदतु। अधुना टेस्टदिर् सन्धारिका यशस्विरीत्या उच्छिन्ना अस्ति। अधुना अग्रिमं सीएमपी इति आदेशं पठितुम् अवसर्पिणीः प्रति पुनः गच्छेम। कदाचित् सञ्चिकाद्वयं समानम् उत भिन्नम् इति द्रष्टव्यं भवति। यदि तद्वयं समानं तर्हि वयं तयोः एकाम् उच्छेत्तुं शक्नुमः। तथा च सञ्चिका गतसंस्करणात् परिवर्तिता अस्ति उत न इति अपि द्रष्टव्यं भवति। एतन्निमित्तं तथैव बहूनाम् अन्यहेतूनां कृते वयं सीएमपी आदेशं प्रयुञ्ज्महे। अनेन सञ्चिकाद्वयं अष्टकशः तुल्यते। फिले1 फिले2 च तोलयितुं वयं लिखामः सीएमपी फिले1 फिले2। यदि सञ्चिकाद्वये अपि यथावत् समाना सामग्री स्यात् तर्हि कोऽपि सन्देशः न दर्श्यते। केवलं संसूचकं दरीदृश्येत। यदि सामग्र्योः भिन्नता भवेत् तर्हि तयोः प्रथमा टर्मिनल उपरि दृश्येत। पश्यामः सीएमपी कथं कार्यं करोति इति। गृहसन्धारिकायां सैम्पल1 सैम्पल2 च इति सञ्चिका द्वयमस्ति। पश्यामः च तयोः किमस्ति इति। टङ्कयतु कैट सैम्पल1 Enter नुदतु। अस्यां This is a Linux file to test the CMP command इति लिखितम् अस्ति। अन्यसञ्चिकायाम् अपि किमपि लिखितं स्यात् तत् द्रष्टुं टङ्कयामः cat sample2 Enter नुदामः च। अस्यां This is a Unix file to test
the cmp command इति लिखितम् अस्ति। अधुना वयम् अस्य सञ्चिकाद्वयस्य कृते cmp आदेशं प्रयुञ्ज्महे। वयं लिखामः cmp sample1 sample2 enter नुदामः च। वयं पश्यामः यत् sample1 sample2 च इति अनयोः प्रथमभेदः निर्दिश्यते। अग्रिम आदेशार्थम् अग्रे गमनात् पूर्वं पटलं स्वच्छीकुर्मः। डब्ल्यूसी इति आदेशः अग्रिम आदेशः अस्ति। सञ्चिकास्थान् वर्णान् शब्दान् पङ्क्तिः च गणयितुम् आदेशः असौ प्रयुज्यते। अस्माकं गृहसन्धारिकायां सैम्पल3 नाम्नः सञ्चिका अस्ति। तस्याः सामग्रीं पश्यामः। तदर्थं टङ्कयामः कैट् sample3 enter नुदामः च। एषा अस्ति सैम्पल3 इत्यस्याः सामग्री। अधुना अस्याः सञ्चिकायाः कृते डब्ल्यूसी इति आदेशं प्रयुञ्ज्महे। तदर्थं वयं लिखामः डब्ल्यूसी sample3 enter नुदामः। आदेशः निर्दिशति यत् सञ्चिकायां 6 पङ्क्तयः 67 शब्दाः 385 वर्णाः च सन्ति। सञ्चिकाभिः सह कार्यं कर्तुम् अस्माकं साहाय्यं कुर्वाणाः केचन आदेशाः सन्ति। इतोऽपि बहवः आदेशाः सन्ति। तथैव अस्माभिः दृष्टस्य प्रत्येकम् आदेशस्य बहवः पर्यायाः सन्ति। man आदेशं प्रयुज्य तेषां विषये अधिकं ज्ञातुम् अहं भवन्तं प्रेरयामि। अनेन पाठः असौ समाप्यते। स्पोकेन ट्यूटोरियल् इति तल्क् तो a टीचर प्रकल्पभागः यः नेशनल मिशन ओन् एजुकेशन थ्रौघ आईसीटी म्हृद् भारत सर्वकारेण साहाय्यीकृतः। अस्य अधिकज्ञानं spoken tutorialorg/nmeict-intro इत्यत्र उपलभ्यते। एतत् पाठ अनुवादकर्त्री इयं घाग नन्दिनी आपृच्छते। भवन्तं संपर्कार्थं धन्यवादाः।